अद्य अहं भवद्भ्यम् आत्मपरिचयस्य विषये दिनचर्यस्य च विषयं संस्कृतभाषया कथयिष्यामि। स्वपरिचय। मम नाम मोहम्मद कैफ अस्ति। अहं शिक्षणशास्त्रमहाविद्यालये पठामि। मम विद्यालयस्य नाम NH पटेल शिक्षणशास्त्रीयमहाविद्यालयः अस्ति। मम पितृनामः श्रीमान् इनायत मियाँ अस्ति। मम मातृनामः श्रीमती मुमताज़ बानु अस्ति। मम अग्रजा भगिन्यः नाम तन्वीर मुस्कान च अस्ति। अहं भालेजनगरे निवसामि। अहं भारतीय अस्मि। मम मित्रस्य नाम अयाज खान अस्ति। मम जन्मस्थान भालेज अस्ति। शैक्षिकदृष्ट्या मया स्नातकोपाधिः MB पटेल आनंद महाविद्यालये उपाध्यायि। अहं परिचारिकाशिक्षकः भवितुम् इच्छामि। स्वदिनचर्याकथनम्। मम नाम मोहम्मद कैफ। अहं प्रतिदिनं 6 वादने उत्तिष्ठामि। अहं सपाद 6 वादने धावनं करोमि। अहं सार्ध 6 वादने स्नानं करोमि। अहं प्रतिदिनं नमजं समर्यामि। अहं 7 वादने अल्पाहारं करोमि। अनन्तरं वृत्तपत्रं पठामि। अहं 9 वादने महाविद्यालये बस्याने गच्छामि। महाविद्यालये अहं प्रार्थनासभासु सम्मिलितः अस्मि। अनन्तरं विविधान् विषयान् पठामि। 3 वादने भोजनं करोमि। सायङ्काले 7 वादने अहं गृहं गच्छामि। रात्रे 8 वादने भोजनं करोमि। अनन्तरं मित्रैः सह वार्तालापं करोमि। अहं रात्रे 10 वादने शयनं करोमि।